ओम श्री गणेशाय नमः। अथ श्री संकष्टहरण गणेशाष्टकम्। विघ्नेशं परमं परात्परतरं सिन्दूर सर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम्।
विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यम् धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः श्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं
मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं
ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यम् धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः श्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर् नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य वृत्त्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं
गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं
त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर् नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं
योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यम् धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुम तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः श्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम्
गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लों लों लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति
वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लों लों लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर् नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं
कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं
धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुम तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लों लों लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यम् धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुम तुंगरूपं गगनपथिगतं
व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयं तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः श्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम् विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वास्निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालम्
ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लों लों लोङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालों ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठठठठ सहितः पल्लवः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडंसे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताक्त्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ताश्रयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः पवित्रा रणभुवि विजये द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसयम्।